रामो विग्रहवान् धर्मः इत्यादि श्रीराम वैशिष्ट्यपरकाणि वाक्यानि बहूनि वयं श्रुतवन्तः। एवं यावत् स्थास्यन्ति गिरयः सरितश्च महीतले तावद् रामायणी गाथा लोकेषु प्रचरिष्यति इति श्रीमद्रामायणस्य वैशिष्ट्यमपि वयं श्रुतवन्तः। बहवः वयं साक्षात् श्रीमद्वाल्मीकिरामायणं श्रुतवन्तः पठितवन्तश्च। बालाः ज्येष्ठाः अपि बहुविधैः रूपैः रामायणकथाम् इत्युक्ते स्वीयभाषायाम् अन्यभाषायामपि पठितवन्तः, कथारूपेण चित्ररूपेण दृष्टवन्तः। तादृशरामायणस्य महान् परिचयः वर्तते भारतदेशे विदेशे अपि। श्रीमद्रामायण अनुगुणं जीवनं भवतु, श्रीमद्रामैव अहं भवेयम् इत्यादि बहूनां लक्ष्यमपि अस्ति जीवने। श्रीमद्रामायणपठनेन सोदरप्रेम, मातृप्रेम, पितृगौरवं, राज्यपालनं, प्रजासंरक्षणं, वाक्यव्यवहारः इत्यादि बहून् विषयान् वयं ज्ञातुं प्रभवामः। तादृशस्य श्रीमद्रामायणस्य रामायणम् ओलिम्पियाड् नाम्ना संस्कृतभारत्याः आन्ध्रप्रदेशविभागः एकां रसप्रश्नासदृशीं परीक्षां चालयन्ती अस्ति। तत्र सर्वे वयं भागं ग्रहीतुं प्रयत्नं करिष्यामः। श्रीमद्रामायणस्य कथापठने अस्माकम् आनन्दः भवति, गौरवमपि भवति।